ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। इदानीं वयं पञ्चदशाध्यायं पठामः। पञ्चदशाध्याये अत्यन्तः प्रसिद्धः श्लोकः अस्ति। अत्यन्तं प्रसिद्धं श्लोकं पठितवन्तः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् इत्ययं श्लोकः अस्माभिः पूर्वकक्षायां पठितः। अत्र श्रीकृष्णः किं वदति? सर्वत्र आदित्यादि रूपेषु वा आदित्यादिगतं तेजः चन्द्रमसि यत् तेजः वर्तते, अग्नौ यत् तेजः वर्तते, तत्सर्वम् अहमेव। एवमेव अहमेव भूतानि धारयामि, अहमेव भूतानि सर्वाण्यपि प्रपञ्चे सर्व जगति अथवा सृष्टौ सर्वाणि भूतानि अहमेव धारयामि इत्युक्तवान्। एवमेव अहमेव ओषधीः पुष्णामि। ओषधीः इत्युक्ते अस्माकम् अन्नस्य किं तत्र मूलं खलु। अन्नस्य राशिः ओषधयः एव। ओषधयः एव अस्माकम् अन्नरूपेण आगच्छन्ति खलु। रूपेण इति न, साक्षात् अन्नमेव ओषधीभ्यो अन्नम् इति। ओषधयः एव अस्माकम् अन्नम् अन्नं तदपि अहमेव इति। एवमेव अहमेव जाठराग्निरूपेण, अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः, अहमेव जाठराग्निः भूत्वा, अर्थात् अन्नमपि अहमेव। अत्त इत्युक्ते यः भुङ्क्ते सोऽपि अहमेव। अन्नमपि अहमेव, अग्निः अपि अहमेव। अत एव यत् अन्नं वयं स्वीकुर्मः तदानीं किं कीदृशी भावना तत्र भवितव्या इत्युक्ते तत्र अस्माकं जठराग्निः यः वर्तते, यो वर्तते, तस्मै अग्नये अहम् इदम् अन्नं समर्पयामि इति दृष्ट्या अस्माभिः अन्नं खादनीयम् इत्यपि अत्र सूचितम्। अत्र शङ्कराचार्यैः तत्र उक्तमासीत्। ये अनया भावनया अग्निष्टोमयागस्य पुण्यमपि प्राप्नुमः इत्यपि एवमस्ति। अहम् उदरवर्धनार्थं वा तुन्दवर्धनार्थं वा खादामि इति न, परन्तु अग्नेः आहुतिरूपेण अहं ददामि इति भावनया खादनीयम् इत्यपि तत्र उक्तम्। एवम् अनन्तरश्लोके अपि इदानीं श्रीकृष्णः किं वदन् अस्ति? विभूतीनां किं तत्र संक्षेपरूपेण विभूतिः संक्षेपेण वदन् अस्ति। इदानीं विभूतयः पूर्वमपि उक्ताः, परन्तु अत्रापि मम यद्यद् दृश्यते तत् सर्वं मम विभूतिरेव इत्येव सः ऐ मीन् तस्य भावना खलु। अत एव अनन्तरश्लोके अपि एवमेव वयं पश्यामः। सर्वस्य चाहं हृदि सन्निविष्टः इत्ययं श्लोकः। तत्रापि वयं भगवतः अथवा परमात्मनः अस्तित्वं सर्वेषु प्राणिषु सर्वेषु भूतेषु अर्थात् सर्वेषां भूतानां अन्तःकरणेषु एक एव परमात्मा वर्तते इति अत्र अस्मिन् श्लोके वर्तते। श्लोकं प्रथमं पश्यामः। श्रीनिवास कृपया श्लोकं पठतु। सर्वस्य चाहं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत्वेदविदेव चाहम्। उत्तमम्। सर्वस्य च अहं हृदि सन्निविष्टः। सर्वस्य च अहं हृदि सन्निविष्टः। मत्तः स्मृतिः ज्ञानम् अपोहनं च मत्तः एव। वेदैः च सर्वैः अहम् एव वेद्यः। वेदान्तकृत् वेदवित् एव च अहम्। लघुशब्दाः एव। अत्र वयं पश्यामः चत्वारि वाक्यानि सन्ति अत्र। सर्वस्य चाहं हृदि सन्निविष्टः इति एकं वाक्यं। मत्तः एव स्मृतिर्ज्ञानम् अपोहनं च इति अन्यत् वाक्यं। वेदैश्च सर्वैः अहमेव वेद्यः इति तृतीयं वाक्यं। वेदान्तकृत् वेदविदेह चाहमिति चतुर्थं वाक्यम्। अहं सर्वेषां हृदि सन्निविष्टः।
सर्वेषां सर्वेषाम् इत्युक्ते सर्वेषां प्राणिनाम् इति, सर्वेषां प्राणिनां हृदि, हृत् शब्दस्य अर्थः वेदान्तशास्त्रे हृत् इत्युक्ते अस्माकं हृदयमिति वदामः खलु, आधुनिकशास्त्रे आधुनिकविज्ञानशास्त्रे हार्ट् इति वदामः। तत् न स्वीकर्तव्यं। हृत् इति शब्देन अन्तःकरणमिति स्वीकरणीयं। यद्यपि हृत् अपि अन्तःकरणेन सम्बद्धः। कथं सम्बद्धः इत्युक्ते अस्माकं मनसः स्थितिः कीदृशी भवति इत्युक्ते सुषुप्तौ अत्र पुरीतत् इति नाड्या गत्वा हृदये तिष्ठति इति वेदान्तशास्त्रे वयं पठामः। मनः सुषुप्तौ मनः न वर्तते खलु। मनः कुत्र लयं गच्छति इत्युक्ते हृदये लयं गच्छति इति वेदान्तशास्त्रं वदति। अतः हृदयस्य मनसः च सम्बन्धः वर्तते एव। हृदयम् इत्युक्ते केवलं तत्र मनसः सम्बन्धः नास्ति इति न, परन्तु अत्र हृदि इत्युक्ते अन्तःकरणमिति स्वीकरणीयम्। सर्वस्य अन्तःकरणे एव तत् चैतन्यस्य प्रतिफलनम् अन्तःकरणे खलु। चैतन्यस्य प्रतिफलनं न तु यद्यपि सर्वत्र वर्तते यद्यपि, परन्तु विशेषतया कुत्र तत्र अभिव्यक्तिः अथवा विशेषरूपेण कुत्र विद्यमानं वर्तते चैतन्यम् इत्युक्ते अन्तःकरणे एव विशेषरूपेण विद्यमानमस्ति इति। अहं सर्वेषां प्राणिनां हृदि सन्निविष्टः, संनिविष्टः, सम्यक् निवेशितः, निविष्टः, सं प्लस् निविष्टः, विषधातुः। विष इत्युक्ते प्रवेशने इति खलु, विषप्रवेशने इति। प्रविश्य विषधातुः विष प्लस् खत, खत प्रत्ययः चेत् विष्टः इति आगच्छति। सन्निविष्टः इति, संनिविष्टः इति। एवं सर्वस्य हृदि अहं सम्यक् प्रतिष्ठितः। सम्यक् प्रतिष्ठितः इत्यपि न, प्रतिबिम्बितः इति वक्तव्यमस्ति। प्रतिबिम्बितः अत्र चैतन्यं जडस्य भागं न भवति खलु, जडस्य भागः न भवति। चैतन्यं जडेन सह न मिलति। यद्यपि प्रतिबिम्बरूपेण वर्तते, तत्र जडे एव मिश्रितं न दृश्यते। एवं सर्वस्य च अहं हृदि सन्निविष्टः। अनन्तरम् अनन्तरं तत्र किं सम्यक् प्रवेशितः। अनन्तरं च मत्तः एव स्मृतिः ज्ञानम् अपोहनं च। मत्तः इत्युक्ते मत्प्रसादादेव, मत्प्रसादादेव मनुष्याणां, मत्तः इत्युक्ते मत्प्रसादान इत्यपि स्वीकरणीयं, परन्तु आत्मनः एव इत्यपि। मत्तः एव इत्युक्ते परमात्मा इति चैतन्यम् इति वदामः खलु, ततः एव इति। मत्तः इत्युक्ते यदि भक्तिभावनया वयं वदामः चेत् तत्र भगवतः प्रसादेन इति वक्तुं शक्नुमः। अथवा शास्त्ररीत्या वक्तव्यं चेत् मत्तः इति शब्देन आत्मनः एव इति। आत्मनः एव इति आत्मनः एव आविर्भावः खलु। सर्वं जगदपि परमात्मनः आविर्भावः एव। परमात्मनः मायाशक्तिः एव इदं जगद्रूपेण तत्र भासते इति खलु अस्माकं सिद्धान्तः। अत एव मत्तः एव स्मृतिः ज्ञानम् अपोहनम् इत्यादीनि कुत्र भवन्ति? अस्माकं बुद्धौ भवन्ति, अन्तःकरणे एव। अस्माकं बुद्धौ बुद्धिवृत्तिः इति वदामः। वृत्तिः इति शब्दस्य अर्थः कः? मम पुरतः किमपि वस्तु वर्तते, यदा एतत् येषां लेखनीं पश्यामि, तदानीं मम मनः अपि वस्तु विषयाकारं प्राप्नोति इति। विषयाकारं मम बुद्धिः अपि प्राप्नोति, मम मनः प्राप्नोति। एवं सा भावना वृत्तिः इति वदामः। तत्र वर्तते अनया इति वृत्तिः इति खलु। मम मनः तत् रूपं प्राप्नोति। एवमेव वृत्तिः। स्मृतिः इत्यपि वर्तते। चित्तवृत्तयः आगच्छन्ति गच्छन्ति, परन्तु तेषां स्मरणं भवति। स्मरणं कुत्र भवति इत्युक्ते अन्तःकरणे एव भवति। चित्तमिति वदामः। मनः, बुद्धिः, अहङ्कारं, चित्तम्, अहङ्कारः चित्तमिति सन्ति खलु। अतः एवं तत्र चित्तं वर्तते खलु, तत्र स्मृतयः भवन्ति। एवं मत्तः स्मृतिः तदपि जड एव। स्मृतिः अपि जड एव, वृत्तिः अपि जडा एव, स्मृतिः अपि जडा एव, सर्वाण्यपि जडानि एव। एवं परन्तु तत्र वृत्तेः चैतन्यस्य प्रतिफलनं वर्तते इति कारणात् चैतन्यमिव भासन्ते तानि सर्वाण्यपि भासन्ते। मत्तः स्मृतिः ज्ञानम् अपोहनं च। स्मृतिः ज्ञानं, ज्ञानम् इत्युक्ते वस्तूनां ज्ञानम्। एवमेव अपोहनम्। अपोहनम् इति शब्देन अपगमनम्, अपगच्छति, विस्मरणमिति।
ज्ञानं वर्तते, स्मृतिः वर्तते। विस्मृतिः, स्मृतिशब्दस्य व्यतिरेकशब्दः कः इत्युक्ते विस्मृतिः। स्मरणं विस्मरणम् अथवा स्मृतिः विस्मृतिः इति। मत्तः एव स्मृतिः विस्मृतिः भवति। कस्य विषयस्य विस्मृतिः इति इत्युक्ते शङ्कराचार्याः लिखन्ति, स्मृतिः ज्ञानं तद् अपोहनं च। अपोहनशब्देन अपगमनम्, अपगच्छति इत्युक्ते स्मृतिः अपगच्छति इत्युक्ते किं, कः अर्थः? स्मृतिः अपगच्छति इत्युक्ते स्मृतिः नास्ति इत्येव। अपगच्छति इत्युक्ते स्मृतिः नास्ति, अर्थात् विस्मरणं जातं, विस्मृतिः जाता। एवं तत्र किं लिखन्ति इत्युक्ते कस्मात् कारणात् इत्युक्ते यथा पुण्यकर्मणां पुण्यकर्मानुरोधेन ज्ञानस्मृतिः भवतः इति लिखन्ति शङ्कराचार्याः। ज्ञानं वा स्मृतिः वा कथं भवतः इत्युक्ते पुण्यकर्मणां पुण्यकर्मानुरोधेन। यदि वयं किमपि किञ्चित् पुण्यकर्म कृतवन्तः, तदानीम् अस्माकं स्मृतिः अपि भवति, ज्ञानमपि भवति। पापकर्मानुरोधेन विस्मृतिः भवति इति। यदि पापकर्म भवति चेत् मनुष्यः तत् अन्तकाले किं भवति? अन्तकाले चिन्तनानि, पापचिन्तनमेव तस्य मनसि भवति, परन्तु उत्तमं चिन्तनं न भवति। उत्तमं चिन्तनं न भवितव्यं। उत्तमं चिन्तनं तत्र भवितव्यं चेत् किं करणीयं? पुण्यकर्माणि करणीयानि। यदि पुण्यकर्माणि कुर्मः तदानीमेव अन्त्यकाले उत्तमाः भावनाः, तत्र तत्र भगवतः प्रसक्तिः तत्र मनसि वर्तते। यदि पापकर्माण्येव कुर्मः तदानीं भगवतः प्रसक्तिः तत्र न भवति। अयं विषयः अत्र ते लिखन्ति शङ्कराचार्याः। पुण्यकर्मानुरोधेन ज्ञानस्मृतिः भवतः, तथा पापकर्माणुरूपेण स्मृतिज्ञानयोः अपोहनं। स्मृतिज्ञानयोः अपोहनम् इत्युक्ते अपायनम्, अपगच्छति, अपगमनं च इति। अनन्तरम् अत्र शङ्करानन्दव्याख्यायां किं लिखितमस्ति इत्युक्ते स्मृतिशब्देन सामान्यतः लौकिकः अर्थः स्वीक्रियते खलु। लौकिकः अर्थः एव स्वीक्रियते। किमपि पुस्तकं पठितवान्, पुस्तके ये ये विषयाः सन्ति इति विस्मरणं जातमिति लौकिकविषयाणां, लौकिकविषये। अथवा अन्तकाले भगवतः स्मरणम् इत्यपि स्वीकर्तुं शक्नुमः। शङ्करानन्दाः किं लिखन्ति इत्युक्ते वेदान्तवाक्यार्थस्मृतिः इति लिखन्ति। वेदान्तवाक्यार्थस्मृतिः अपि भगवतः प्रसादेन एव भवति। यदि भगवतः प्रसादः नास्ति चेत् वेदान्तवाक्यानामपि विस्मरणं भवति। तत्त्वमसि इत्यादि वाक्यानाम् अर्थः बुद्धौ सम्यक् प्रकाशते इति। तत्त्वमसि अथवा अहं ब्रह्मास्मि इत्यादि वाक्यानि सन्ति, तेषाम् अर्थः बुद्धौ कथं वर्तते इत्युक्ते भगवतः प्रसादेन इति ते लिखन्ति। कथं वा स्वीकर्तुं शक्नुमः? सामान्यरूपेण वा स्वीकर्तुं शक्नुमः, अथवा अन्तकाले भगवतः स्मरणम् इत्यपि स्वीकर्तुं शक्नुमः, अथवा शङ्करानन्दैः लिखितरीत्या वेदान्त वाक्यार्थस्मृतिः इत्यपि स्वीकर्तुं शक्नुमः। ते लिखन्ति एतेन भेददृष्टिः वेदान्त तस्मिन्नेव सर्वमिदं ब्रह्म मत्तः स्मृतिः तत्र कुत्रचिदस्ति। आचार्यरूपेण वेदान्तार्थप्रकाशनं भेददृष्टेः अनवकाशः मत्तः स्मृतिः ज्ञानमपोहनं च यस्मिन्नेव आत्मस्वहमिदं ब्रह्मैव इति। सर्वस्य स्वस्य च ब्रह्ममात्रज्ञानं च भवति। मदुपास्ति विहीनानां मलिनबुद्धीनां रागादिदोषदुष्टानां यदि भगवतः उपासनं न कृतवन्तः, मलिनबुद्धीनाम् एवमेव रागादिदोषदुष्टानां, रागादिदोषाः सन्ति मनसि, एवं किं भवति इत्युक्ते स्मृतिज्ञानयोः अपोहनं भवति इति ते लिखन्ति। अर्थात् भगवतः प्रसादादेव वेदान्तशास्त्राणाम् अर्थबोधः अपि भवति इति ते लिखन्ति। अनन्तरं च वेदैश्च सर्वैः अहमेव वेद्यः। वेदैश्च सर्वैः वेदैः इत्युक्ते वेदाः चत्वारः इति वयं जानीमः। वेदैश्च सर्वैः इति शब्देन किं स्वीकरणीयम् इत्युक्ते वेदसम्बन्धिग्रन्थाः सन्ति, शास्त्राणि सन्ति खलु।
वेदसम्बन्धीनि शास्त्राणि इत्युक्ते वेदाङ्गाः सन्ति। यथा शिक्षा, व्याकरणं, निरुक्तं, ज्योतिषं, कल्पः इत्यादीनि सन्ति खलु। षट् वेदाङ्गानि सन्ति। वेदाङ्गानि एवमेव मीमांसा इत्यादि शास्त्राणि, एतानि सर्वाण्यपि तत्र वेदशब्देन स्वीक्रियन्ते कैश्चिदाचार्यैः। अत्र कस्मात् कारणात् इत्युक्ते वेदानां सर्वेषाम् अथवा वेदान्तशास्त्रग्रन्थानां सर्वेषां तात्पर्यं किम् इत्युक्ते अद्वये ब्रह्मणि तात्पर्यम् इति शङ्कराचार्याणां भाष्ये वयं पश्यामः। कुत्र इत्युक्ते ब्रह्मसूत्रभाष्ये आरम्भे एव सर्वेषां वेदान्तानाम् अद्वये ब्रह्मणि तात्पर्यम् इति ते लिखन्ति। ब्रह्मज्ञानमेव तत्र विवक्षितं, ब्रह्मज्ञानमेव अत्र अत्यन्तं मुख्यरूपेण उक्तम् इति। वेदैश्च सर्वैः अहमेव वेद्यः। अहं वेदान्तानां लक्ष्यं किम् इत्युक्ते ब्रह्म आत्मज्ञानमेव। वेदान्ताः किं वदन्ति? प्रप्रथमं सर्वे विषयाः तत्रैव दृश्यन्ते। यथा कर्म अपि तत्र दृश्यते, कर्म दृश्यते, उपासनं दृश्यते, एवमेव भक्तिः दृश्यते। कर्म कस्मात् कारणात् उक्तम् इत्युक्ते साधारणतया मनुष्यः किं करोति? प्राकृतबुद्धिः भवति। प्राकृतबुद्धिः यदा भवति तदा स्वाभाविकं कर्म इत्युक्ते किं ह्यूमन् इन्स्टिङ्क्ट् इति वदामः। इन्स्टिङ्क्ट् स्वीकृत्य गच्छति, अर्थात् निषिद्धं कर्म करोति। मनुष्यः पापिष्टं कर्म करोति, निषिद्धं कर्म करोति। तत् तस्मात् बहिः आनेतुं, तस्मात् निषिद्धकर्मणः बहिः आनेतुं you have to wean him away from bad activities. So निषिद्धकर्मणः बहिः आनेतुं काम्यं कर्म निर्दिशति वेदः। काम्यं कर्म इत्युक्ते एवं कुरु, एवं करोति चेत् तव सुखमपि भवति, मरणानन्तरं स्वर्गसुखानि अनेकानि भवन्ति, पुण्यमपि प्राप्नोषि इत्येवम्। इहलोके अपि यद्यत् त्वम् इच्छसि तत् सर्वमपि त्वं प्राप्नोषि इत्येवं किञ्चिदिव प्रलोभ्य, मनुष्यं प्रलोभ्य उत्तमकर्मसु प्रवर्तयति। शनैः शनैः सह कथं काम्यकर्माणि अपगच्छन्ति। काम्यकर्मणः काम्यकर्माणि यदा अपगच्छन्ति तदा मनुष्यः किं करोति? कर्मयोगे प्रविशति। कर्मयोगे किञ्चित् चित्तशुद्धिं प्राप्नोति। एवमेव अनन्तरं किञ्चित् ध्यानयोगे प्रविशति। ध्यानयोगः, आत्मसंयमयोगः इत्यादि उपायाः सन्ति खलु। एवम् एते सर्वे उपायाः कस्मात् कारणात् उक्ताः इत्युक्ते अहमेव वेद्यः, अर्थात् ब्रह्मज्ञानं प्राप्तुमेव एते सर्वे उपायाः तत्र उक्ताः इति। वेदैश्च सर्वैः अहमेव वेद्यः। एवमेव शनैः शनैः किम् आत्मसंयमयोगेन वैराग्यं प्राप्नोति। वैराग्यम् एकत्र, ज्ञानम् एकत्र, द्वयोः किं मेलनेन सः ज्ञानम् आत्मज्ञानी भवति इति अत्र विषयः। वेदैश्च सर्वैः अहमेव वेद्यः, वेदितव्यः। अहमेव वेद्यः इत्युक्ते अहमेव वेदितव्यः। एवमेव वेदान्तकृत् वेदवित् एव च अहम्। अहं वेदान्तकृत्, अहं वेदवित् इति वदति। अर्थात् भगवान् एवं न वदति अहमेव वेदान्तवित्, वेदार्थवित्, अहमेव वेदवित् इति वदामः चेत् सर्वे वेदविदः कुत्र गच्छन्ति? सर्वे वेदविदः, सर्वे जनाः अनेके ज्ञानिनः सन्ति खलु, ते कुत्र गच्छन्ति? ते अपि वेदविदः एव। अत्र अध्यायस्य आरम्भे एव श्रीकृष्णः उक्तवान्, किम् उक्तवान्? यः इमं संसारवृक्षं छिनत्ति स एव वेदवित् इति उक्तवान् खलु। श्लोकः कः तत्? सः श्लोकः असङ्गशस्त्रेण दृढेन हित्वा तदनन्तरं च प्रथमश्लोके एव ऊर्ध्वमूलमधःशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। एतत् इमं वृक्षं यः वेद, इमं वृक्षं यः छिनत्ति स एव वेदवित् इति तत्र उक्तवान् खलु। अर्थात् अनेके जनाः तत्र सन्ति, अनेके ज्ञानिनः तत्र सन्ति, ये संसारवृक्षं छित्त्वा वेदविदः जाताः। ते सर्वेपि अत्र विवक्षिताः। वेदवित् यः भवति सोऽपि मम विभूतिः एव इति अत्र अर्थः।
अहमेव वेदान्तकृत् अहमेव वेदवित् इति न। वेदांत यद्यपि श्रीकृष्णः अत्र वेदार्थसम्प्रदायकृत् वेदान्तकृत् इति शब्दस्य किं लिखन्ति इत्युक्ते शङ्कराचार्याः वेदान्तार्थसम्प्रदायकृत् इति शङ्कराचार्याः लिखन्ति। वेदान्तार्थस्य सम्प्रदाय सम्प्रदायं कृतवान् इति। सम्प्रदायशब्दस्य अर्थः कः? सम्प्रदाय इति। दाय दाय दानं सम्यक् प्रदीयते इति। अर्थात गुरोः शिष्य प्राप्नोति, पुनः सः शिष्यः एव गुरुर्भवति, पुनः स्वस्य स्व शिष्याय बोधयति, अथवा पितुः सकाशात् पुत्रः प्राप्नोति। एवमेव परम्परया परम्परया अयमेव सम्प्रदायः इत्यपि तत्र शब्दः वर्तते खलु, सम्यक् प्रदीयते इति। सम्यक् तत्र यत् पूर्वजैः उक्तं, यत् आचार्यैः उक्तं, यत् भगवता उक्तं तदेव ज्ञानं वयं शिष्येभ्यः पुत्रेभ्यः वा शिष्येभ्यः वा जनेभ्यः वा दद्मः। एवमेव स एव एवम् एवं प्रधानमेव प्रधानस्य नाम एव सम्प्रदायः इति। वेदान्तार्थसम्प्रदायकृत् यः वेदार्थसम्प्रदायकृत् भवति सः मम विभूतिरेव इति। उदाहरणतया शङ्कराचार्याः इत्यादि आचार्याः बहवः सन्ति खलु। ये सर्वे व्याख्याकाराः सन्ति, ये सर्वेपि वेदान्त अर्थसम्प्रदायकृतः कृतः एव, वेदान्तार्थसम्प्रदायकृतः एव ये सर्वे, एते सर्वे अपि, ते सर्वे अपि मम विभूतयः एव इति श्रीकृष्णः वदति। एवमेव वेदवित् यः आत्मज्ञानी भवति सोऽपि मम विभूतिः एव इति। तदपि शङ्करानन्दभाष्ये तत्र सम्यक् लिखितमस्ति। एते मम विभूतयः एव इति तत्र लिखन्ति शिष्येभ्यः। यद्वा लोके शिष्येभ्यः आचार्यरूपेण वेदान्तार्थप्रकाशनकर्ता अहमेव। लोके शिष्येभ्यः आचार्यरूपेण वेदान्तार्थप्रकाशनकर्ता अहमेव। ज्ञानी भूत्वा यः वेदान्तशास्त्रम् अध्यापयति सोऽपि अहमेव इति श्रीकृष्णः वदति। वेदवित् वेदार्थं ब्रह्म निर्विशेषं यः स्वात्मना वेत्ति स वेदवित्। अहमेव तत् अहं ब्रह्मास्मि इति यः वेत्ति स एव वेदवित्। वेदान्तकृत् वेदवित् द्वौ अपि मम विभूति एव इति अत्र अर्थः इति। ते तत्र द्वौ अपि मम विभूति एव, द्वे न द्वौ, द्वौ अपि मम विभूति एव इति शङ्करानन्दव्याख्यायां वर्तते। अर्थात् किं तत्र ये सर्वेषाम् अन्तःकरणेषु अहमेव चैतन्यरूपेण अस्मि, मत्तः एव स्मृतिः ज्ञानमित्यादि। एवमेव वेदैश्च सर्वैः अपि वेदैः अहमेव वेद्यः इति। सर्वे वेदान्तकृतः वेदविदः सर्वे अपि मम विभूतयः एव इति अस्य श्लोकस्य अर्थः। अनन्तरश्लोकं पठतु श्रीनिवास। द्वाविमौ तथैव आचार्य। द्वाविमौ पुरुषौ लोके। द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। द्वौ इमौ पुरुषौ लोके क्षरः च अक्षरः एव च अक्षरः एव च। क्षरः सर्वाणि भूतानि, कूटस्थः अक्षरः उच्यते, अक्षरः उच्यते इति। अत्र किं लोके, लोके इत्युक्ते संसारे, संसरति इति संसारः खलु। लोके इत्युक्ते जननमरणचक्रे ये वसन्ति ते लोके इत्युक्ते जननमरणचक्रे ये जनाः वसन्ति ते सर्वे अपि। द्वौ स्तः, कौ द्वौ इत्युक्ते द्वौ इमौ पुरुषौ। पुरुषशब्दस्य अर्थः कः? पुरुषेते इति पुरुषः खलु। पुरुषेते इत्युक्ते चैतन्यरूपेण सर्वेषु ऊर्षु अथवा सर्वेषु शरीरेषु यः शेते, यः तिष्ठते, यः प्रकाशते स एव पुरुषः इति खलु। अर्थात् जीवः इति। जीवः द्वौ लोके, लोके द्वौ, लोके जीवद्वयं वर्तते। कौ तौ इत्युक्ते द्वौ द्वाविमौ पुरुषौ लोके। कः? क्षरः च अक्षरः एव च। क्षरः, क्षरः इत्युक्ते यत् नश्यति, यः नश्यति स एव क्षरः खलु।
किं क्षरः पुरुषः अक्षरः पुरुषः इति पुरुषद्वयम् अत्र अस्मिन् श्लोके उक्तं। क्षरः पुरुषः, अक्षरः पुरुषः इति पुरुषद्वयम्। क्षरः इत्युक्ते किं? विनाशि। वयं सर्वेपि अर्थात् तदेव वदति व्याख्यायाम् अनन्तरे क्षरः इत्युक्ते क्षरति, विनश्यति इति। वयं सर्वेपि विनाशशीलिनः एव। अर्थात् सर्वे प्राणिनः अपि विनश्यन्ति। कस्मात् कारणात् विनश्यन्ति इत्युक्ते अस्माकं शरीराणि सर्वाण्यपि पञ्चभूतेभ्यः एव निर्मितानि खलु। पंचभूतेभ्यः एव निर्मितानि। पंचभूतेभ्यः एवमेव प्राणशक्तिः वर्तते। पंचभूतेभ्यः निर्मितानि एतानि। तानि सर्वाण्यपि किञ्चित् कालं तिष्ठन्ति, अनन्तरं नश्यन्ति एव। एवं क्षरः अक्षरः एव च। क्षरशब्दस्य व्याख्यायां कार्योपाधिः इति। क्षरमित्युक्ते कार्यं। कार्यस्य कारणं किम् इत्युक्ते वयं सर्वे अपि कार्याणि एव। कार्यमित्युक्ते प्रोडक्ट्स् इति। कार्यमित्युक्ते ड्यूटी इति न स्वीकरणीयं। कार्यं शब्दस्य अस्मिन् सन्दर्भे ड्यूटी इति न स्वीकरणीयं। कार्यमित्युक्ते यत् कृतं, यत् घटः कार्यं, मृत् कारणं, मृत् इति कारणं, घटः इति कार्यम्, एवं प्रोडक्ट्, डेरिवेटिव् इति वा, विकारः इति वा। एवं घटः कार्यम्। एवमेव जीवः, जीवः इत्युक्ते व्यष्टि शरीरं यद् वर्तते तत् कार्यं। कारणं किम् इत्युक्ते सर्वेषां भूतानां कारणम् एकमेव। सर्वेषां भूतानां कारणम् इत्युक्ते माया अथवा प्रकृतिः, मायाशक्तिः इति वदामः। सा शक्तिः एव अस्मिन् सन्दर्भे अक्षरः इति उक्तम्। अक्षरशब्देन अन्यत्र अन्यसन्दर्भेषु कदाचित् वयम् अक्षरशब्देन ब्रह्म, परब्रह्म इति स्वीकुर्मः। सन्दर्भानुसारेण, सन्दर्भं दृष्ट्वा एव अर्थः स्वीकरणीयः खलु। अन्यस्मिन् सन्दर्भे यदि अक्षरः इति शब्दः वर्तते चेत् मायाशक्तिः इति न स्वीकरणीय, केवलम् अस्मिन् सन्दर्भे एव। कस्मात् कारणात् इत्युक्ते अत्र पुरुषत्रयमुक्तं। पुरुषत्रयम् क्षरः पुरुषः, अक्षरः पुरुषः, पुरुषोत्तमः। पुरुषोत्तमः इति अनन्तरश्लोके आगच्छति। अतः पुरुषत्रयमुक्तम्। अस्मिन् श्लोके केवलं पुरुषद्वयमुक्तम्, अनन्तरश्लोके पुरुषोत्तमः इत्यपि उच्यते। अत एव पुरुषोत्तमस्य अपेक्षया अक्षरं न भवति, तथापि क्षरस्य अपेक्षया अक्षरम् इति। अस्माकं शरीराणाम् अपेक्षया अक्षरः। एवं एवं स्वीकरणीयमत्र। अक्षरशब्देन मायाशक्तिः इति अत्र लिखन्ति। इदं कार्यम्। इदमित्युक्ते अस्माकं व्यष्टिशरीराणि कार्याणि। सर्वेषां व्यष्टिशरीराणां कारणं किम् इत्युक्ते किं मायाशक्तिः एव कारणम्। सा शक्तिः इत्युक्ते तत्र मायावच्छिन्नं चैतन्यम् ईश्वरः इति ईश्वरं स्वीकुर्मः चेत् सः कारणोपाधिः इति। तस्यापि विलयं, तस्यापि प्रलयं तत्र कदा गच्छति इत्युक्ते महाप्रलये ब्रह्मापि, हिरण्यगर्भब्रह्मा अपि तस्यापि प्रलयं भवति इति वयं पश्यामः खलु। अतः मायाशक्तिः कारणोपाधिः इति वदन्ति। कार्योपाधिः अयं जीवः, कारणोपाधिरीश्वरः इति एकं वाक्यम् अपि वर्तते वेदान्तशास्त्रे। कार्योपाधिरयं जीवः, कारणोपाधिरीश्वरः इति। उभौ अपि उपाधिद्वयमेव, उभे अपि उपाधिद्वयमेव। कार्यं व्यष्टि अपि उपाधिरेव, अस्माकं शरीरमेव उपाधिः। मांसं, मज्जा, अस्थि, रक्तम् इत्यादीनि सर्वाणि सन्ति खलु। शरीरमेव उपाधिः। तत्र एवमेव कारणोपाधिः अक्षरः न क्षरति। कस्मात् कारणात् न क्षरति? अस्य अपेक्षया, क्षरस्य अपेक्षया न क्षरति। मायाशक्तिः सर्वदा वर्तते, परन्तु मायावच्छिन् हिरण्यगर्भ इति वदामः खलु। हिरण्यगर्भस्य पुनः किं भवति? महाप्रलये हिरण्यगर्भः अपि अपगच्छति। अनन्तरम् अन्यः ब्रह्मा आगच्छति इति वयं पश्यामः। मायाशक्तिः सर्वदा वर्तते। अत्र कारणोपाधिः इति कस्मात् कारणात् अक्षरः इति उक्तम् इत्युक्ते शङ्कराचार्याणां भाष्यं वयं पश्यामः चेत् आनन्त्यात् इति ते लिखन्ति। क्षरः, क्षरश्च अक्षरः। क्षरति इति क्षरः विनाशिः इति एको राशिः। राशिः इत्युक्ते वन् केटगरी।
अपरः पुरुषः अक्षरः तद्विपरीतः भगवतः मायाशक्तिः इति। अनेक संसारी जन्तु काम कर्मादि संस्काराश्रयः इति। वयं सर्वेपि व्यष्टिजीवाः। व्यष्टिशरीराणि अस्माकं सर्वेषामपि। व्यष्टिशरीरं नश्यति, अनन्तरं च सूक्ष्मशरीरस्य किं भवति? सूक्ष्मशरीरम् अन्यत् स्थूलशरीरम् अन्यत् स्थूलशरीरं स्वीकरिष्यति। परन्तु मायाशक्तिः इत्युक्ते सर्वदा वर्तमानमेव भवति। तत् वर्तमानमेव भवति। अस्माकं शरीराणाम् अपेक्षया मायाशक्तिः अथवा ईश्वरशक्तिः अथवा हिरण्यगर्भः सर्वदा वर्तमानः एव भवति खलु। अनेक संसारि जन्तु काम कर्मादि संस्काराश्रयः। अनेकानि कर्माणि कृतवन्तः। अस्माकं कर्म संस्काराः अनेकाः सन्ति। तेषां सर्वेषामपि आश्रयः। आश्रयः इत्युक्ते स्टोर् हौस् वत्। अस्माकं सर्वेषां कर्मणां संस्काराणां स्टोर् हौस् रूपेण ईश्वरः भवति इति। एवं तत्र किं स्वयमेव भगवान् अनेक स्वयं शरः सर्वाणि भूतानि संसार बीज अनन्त्यात् न क्षरति इति अक्षरः इति शङ्कराचार्याः लिखन्ति। संसार बीज अनन्त्यात् न क्षरति। संसारस्य बीजः कः इत्युक्ते कर्म एव। संसारस्य बीजः किं? कर्म। कर्मवशादेव वयं कर्मफलं प्राप्तुं तत्र तत्र जन्म प्राप्तवन्तः खलु। अतः बीजाः अनन्ताः सन्ति। अनन्ताः बीजाः सन्ति। अत एव अक्षरः। एकं शरीरं नश्यति, अन्यत् शरीरम् आगच्छति खलु। एकस्य जीवः इत्येव न, अनन्ता जीवाः अनन्ताः सन्ति खलु। एवं अनन्त्यात्, तेषाम् अनन्त्यात् इत्युक्ते इन्फिनिट् नम्बर् आफ् जीवास्। सो दट् अत एव अक्षरः इति। जीवानाम् अनन्त्यात् अक्षरः इति तत्र उक्तम्। क्षरः सर्वाणि भूतानि। सर्वाणि भूतान्यपि एकस्मिन्नेव एकस्यां राशौ तत्र स्थापितानि। क्षरः इति। क्षरः इत्युक्ते दट् ఈస్ डिकेयिङ्ग् इति एकं केटगरी। अण्डिकेयिङ्ग् इति अनन्तर केटगरी इति। क्षरः सर्वाणि भूतानि पञ्चभूतात्मकानि इति कारणात् वयं सर्वे अस्माकं शरीराणि पञ्चभूतात्मकानि। अत एव सर्वे अपि क्षरः इति उच्यन्ते। कूटस्थः अक्षरः उच्यते। कूटस्थः। कूटस्थः। कूटस्थः इत्युक्ते कूट इव स्थितः इति। कूटशब्दस्य कूटः इत्युक्ते राशिः इति, ह्यूज् मास् इति वत्। कूट इव स्थितः इति। कूटशब्दस्य अन्यः अर्थः अपि वर्तते। उदाहरणतया पूर्वस्मिन् काले इदानीन्तनकाले कथं ऐरन् फैक्टरी इत्यादि सन्ति खलु। तेषु अनेकानि नूतनानि ग्याड्जेट्स् सन्ति। तत्र नूतनप्रक्रिया नूतनरीत्या वस्तूनां निर्माणं भवति। परन्तु प्राचीनकाले किं भवति स्म इत्युक्ते तत्र कश्चित् लोहकारः वर्तते। लोहकारः इत्युक्ते सम् ऐरन् स्मित् इति वदामः। लोहकारस्य वर्क् कर्मस्थले इत्युक्ते वर्क् प्लेस् तत्र स्थूलः अयः पिण्डः भवति। कश्चित् स्थूलः अयः पिण्डः सालिड् ऐरन् ऐरन् बाल् नाट् बाल् ऐरन् स्टाण्ड्। तस्योपरि तस्य उपरि किं करोति सः? तप्तं लोहं स्वीकृत्य तप्तलोह किं दण्डं वा किमपि लोहदण्डं स्वीकृत्य अनन्तरं च तस्य उपरि स्थापयित्वा कस्य उपरि? स्थूललोहस्य उपरि स्थापयित्वा स्थूललोहस्य नाम आङ्ग्लभाषायाम् एन्विल् इति वदामः। ANVIL एन्विल् इति। तस्य उपरि स्थापयित्वा तस्य ताडनं कुर्वन्ति मुद्गरेण। तदपि लोहमुद्गरेण ताडयन्ति। हेमरिङ्ग् एवं करोति चेत् लोहखण्डः किं भवति? लोहखण्डः खड्गरूपेण वा छुरिकारूपेण वा अन्यत् यत् यत् रूपम् अपेक्षितं तत् रूपं स्वीकरोति। एवं कूटस्थः कूट इव स्थितः। तप्तलोह किं तत्र तप्तलोहे विकारः भवति। परन्तु तत् स्थूललोहपिण्डः यत् वर्तते तत्र विकारः न वर्तते। अर्थात् कूट इव स्थितः इत्युक्ते अविकारिरूपेण निर्विकारिरूपेण वर्तते इति अत्र कूटस्थः इति। कूटशब्दस्य अर्थः सोऽपि अर्थः वर्तते।
अत्र कूटः राशिः इव स्थितः इति शङ्कराचार्याणां भाष्य राशिरिव स्थितः राशिः इव स्थितः इति शङ्कराचार्याः लिखन्ति। कस्मात् कारणात् इत्युक्ते संसारस्य बीजाः अनेके बीजाः सन्ति इति। अत्र कूटस्थः उच्यते इति किं संसारबीज अनन्त्यात्। अत्र अस्मिन् श्लोके किं दृष्टवन्तः वयम् इत्युक्ते कार्योपाधिः कारणोपाधिः इति शब्दद्वयम्। अत्र वेदान्तशास्त्र विद्यार्थिभिः एतादृशाः शब्दाः ज्ञातव्याः भवन्ति। कार्योपाधिः कारणोपाधिः इत्युक्ते शरीरमपि अस्माकं शरीरमपि उपाधिरेव खलु। हिरण्यगर्भस्य इति अन्यः उपाधिः एव, हिरण्यगर्भस्यापि उपाधिरेव कारणोपाधिः। हिरण्यगर्भस्य नामान्तरमेव ईश्वरः इति वदामः, ईश्वरस्य नामान्तरमेव मायाशक्तिः इति वदामः। मायाशक्तिः इति यद्यपि सर्वदा वर्तते, हिरण्यगर्भः हिरण्यगर्भस्य कल्पान्ते महाकल्पान्ते लयः भवति, महाकल्पान्ते लयः भूत्वा अनन्तरम् अन्यः हिरण्यगर्भः आगच्छति इति। तावत्पर्यन्तं सः अक्षरः एव। एवं स्वीकरणीयं। मायाशक्तिः सर्वदा भविष्यति एव। माया कदा अपगच्छति इत्युक्ते यदा जीवः अहं ब्रह्मास्मि इति ज्ञानं प्राप्नोति तदा एव माया अपगच्छति। तावत्पर्यन्तम् अस्माकं दृष्ट्या माया वर्तते, सर्वेषां दृष्ट्या माया वर्तते, परन्तु यः ज्ञानी भवति तस्य दृष्ट्या माया न भवति इति अत्र विषयः। इदानीम् अत्र विरमामः। अत्र किम् अन्यत् वर्तते अस्मिन् श्लोके? कूटस्थः अक्षरः उच्यते। अत्र कार्योपाधि एवम् एतावदेव। अत्र विरमामः। ओम तत्सत्।